कुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणदोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमम् शम्भोर्मकुटभूषणं धरणिगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्कुकलिकाश्यामं रूपेण प्रदिमम्बुधम् सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमृणालाभम् दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्बोधं तं नमामि शनैश्वरम् र्द्धकायं महावीर्यं चन्द्रादित्यभिमर्दनम् सिंहिकागर्भसम्भोदं तं राघुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकम् रौद्रं रौद्रात्मकं घोरम् तम् केदुं प्रणमाम्यहम्